आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन, वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि, ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। सर्वेषां हार्दं स्वागतम्। आदौ कण्ठपाठाभ्यासः, शब्दरूपाणि धातुरूपाणि च। फणिराज महोदय नमस्ते। हरि ओम् महोदय। पाठयामि, अनुवदतु। चकारान्तः पुल्लिङ्गः जलमुच् शब्दः। चकारान्तः पुल्लिङ्ग जलसुप्त शब्दः। जलमुच् शब्दः। जलमुच्च शब्दः। जलमुचौ जलमुचः। जलमुच् जलमुचौ जलमुचः। हे जलमुक् हे जलमुचौ हे जलमुचः। हे जलमुच हे जलमुचौ हे जलमुचः। जलमुचं जलमुचौ जलमुचः। जलमुचन् जलमुचौ जलमुचः। जलमुचा जलमुग्भ्यां जलमुग्भिः। जलमुचा जलमुखं क्षम्यतां जलमुचा जलमुग्भ्यां जलमुख्यां जलमुखिः। जलमुग्भिः। जलमुभिः। जलमुचे जलमुग्भ्यां जलमुग्भ्यः। जलमुचे जलमुभ्यां जलमुभ्यः। जलमुचः जलमुग्भ्यां जलमुग्भ्यः। जलमुचः जलमुभ्यां जलमुभ्यः। जलमुचः जलमुचोः जलमुचाम्। जलमुचः जलमुचोः जलमुचाम्। जलमुचि जलमुचोः जलमुक्षु। जलमुचि जलमुचोः जलमुक्षु। उत्तमम्। धन्यवादः। तत्र जलमुक् इति प्रथमा विभक्तौ जल हे जलमुक् इत्येव उच्चारणं कुर्मः। अग्रे श्रीनिवास महोदय। नमस्ते महोदय। नमस्ते। पाठयामि, अनुवदतु। जकारान्तः पुल्लिङ्गः भिषज शब्दः। जकारान्तः पुल्लिङ्गः ईषज शब्दः। भिषजौ भिषजः। भीषक् भीषजौ भीषजः। हे भिषजौ हे भिषजः। हे भिषक् हे भिषजौ हे भिषजः। भिषजं भिषजौ भिषजः। भिषजं भिषजौ भिषजः। भिषजाभिषग्भ्यां भिषग्भिः। भिषजाभिषभ्यां भिषद्भिः। भिषजे भिषग्भ्यां भिषग्भ्यः। भिषजे भिषग्भ्यां भिषग्भ्यः। भिषजः भिषजोः भिषजाम्। भिषजः भिषग्भ्यां भिषग्भ्यः। भिषजः भिषजोः भिषजाम्। सम्यक् उक्तम्। भिषजि भिषजोः भिषक्षु। भिषजि भिषजोः भिषक्षु। धन्यवादः महोदय। धन्यवाद। श्रीलता भगिनी। नमस्ते। नमस्ते। जकारान्तस्त्रीलिङ्गः स्रज शब्दः।
जकारान्तः स्त्रीलिङ्गः स्रज शब्दः स्रक् स्रजौ स्रजः स्रक् स्रजौ स्रजः हे स्रक् हे स्रजौ हे स्रजः हे स्रक् हे स्रजौ हे स्रजः स्रजं स्रजौ स्रजः स्रजं स्रजौ स्रजः स्रजा स्रग्भ्यां स्रग्भिः स्रजा स्रग्भ्यां स्रग्भिः स्रजे स्रग्भ्यां स्रग्भ्यः स्रजे स्रग्भ्यां स्रग्भ्यः स्रजः स्रग्भ्यां स्रग्भ्यः स्रजः स्रग्भ्यां स्रग्भ्यः स्रजः स्रजोः स्रजां स्रजः स्रजोः स्रजाम् चतुर्थी पाठितं वा पाठितम् अस्तु स्रजि स्रजोः स्रक्षु स्रजि स्रजोः स्रक्षु मैम व्हाट्स द मीनिंग ऑफ स्रज माला इति अर्थः गार्लैंड गार्लैंड ओके अस्तु धन्यवादः धन्यवादः अग्रे गतपर्याये पठधातोः तथा वन्द्धातोः विधिलिङ्गलकाररूपाणि ज्ञातवन्तः वयम् एकवारं तस्यैव पुनराभ्यासं कुर्मः अनन्तरं वाक्यरचना कथं भवति इति पश्यामः वेङ्कटरमण महोदय नमस्ते पठधातोः विधिलिङ्गलकारपरस्मैपदरूपाणि पठधातोः विधिलिङ् लकार परस्मैपदिरूपाणि पठेत् पठेद् पठेतां पठेयुः पठेत् पठेत् पठेतां पठेयुः पठेः पठेतं पठेत पठेः पठेतां पठेत पठेयं पठेव पठेम पठेयं पठेव पठेम। उत्तमं महोदय धन्यवादः। in the same way एवं धातुः एवं धातवः इत्यत्र यद् लिस्ट् दत्तमस्ति तेषामपि प्रयोगः एवमेव भवति उदाहरणार्थं लिख् इति धातुः अस्ति लिखेत् लिखेतां लिखेयुः लिखेः लिखेतं लिखेत लिखेयं लिखेव लिखेम एवं हस् इति अस्ति चेत् हसेत् हसेतां हसेयुः हसेः हसेतं हसेत हसेयं हसेव हसेम इति एवं रूपाणि भवन्ति तत्र यथा लट्लकारे प्रथमपुरुषे तत्शब्दः एतत्शब्दः पुनः भवत्शब्दः कर्तृरूपेण भवन्ति तद् अत्रापि समानमेव नामपदानि अपि बालकः पठेत् बालिका पठेत् सा पठेत् तौ पठेतां ते पठेयुः त्वं पठेः युवां पठेतं यूयं पठेत अहं पठेयम् आवां पठेव वयं पठेम इति एवं वाक्यानि भवन्ति माधवराजु महोदय नमस्ते भगिनी नमस्ते वन्द् धातोः विधिलिङ्गलकार आत्मनेपदरूपाणि वन्द् धातोः विधिलिङ् लकार आत्मनेपदरूपाणि वन्देत वन्देयातां वन्देरन् वन्देत वन्देयातां वन्देरन् वन्देथाः वन्देयाथां वन्देध्वं वन्देत्थाः वन्देयाथां वन्देध्वम् वन्देय वन्देवहि वन्देमहि वन्देय वन्देवहि वन्देमहि उत्तमम्
एवम् अत्रापि लघुधातोः अपि रूपाणि तथैव भवन्ति। लभेत, लभेयातां, लभेरन्, लभेथाः, लभेयाथां, लभेध्वं, लभेय, लभेवहि, लभेमहि। सेंटेंस फॉर्मेशन आल्सो। बालकः वन्देत, बालकौ वन्देयातां, बालकाः वन्देरन्, त्वं वन्देथाः, युवां वन्देयाथां, यूयं वन्देध्वम्, अहं वन्देय, आवां वन्देमहि, वयं वन्देमहि। एवं वाक्यानि भवन्ति। तर्हि विधिलिङ्गकारः कदा उपयोगं कुर्मः? संभावनार्थे। It might happen or I might read इत्यादि यदा वाक्यप्रयोगं कुर्मः तदानीं भवति। तर्हि कानिचन वाक्यानि पश्यामः। Let us see some sentences in विधिलिङ्गकार। अत्र भूधातुः अस्ति। भूधातोः यथा भवेत् इति प्रथम पुरुषे एकवचने, भवेत्, भवेयातां, भवेयुः। एवं गम धातोः आ इति उपसर्गः आगच्छेत्। अत्रापि भूधातुः तृतीये वाक्ये स्यात् इति। भूधातुः अस्ति, स्तः, सन्ति इति लट्लकारे वयं रूपाणि ज्ञातवन्तः। तस्यैव विधिलिङ्गकार रूपाणि स्यात्, स्यातां, स्युः इति भवति। एवं वाक्यानि पठामः। कः पठति? सुजाता भगिनी। नमस्ते महोदय। नमस्ते। नमस्ते। अद्य सायं वृष्टिः भवेत्। It might rain today evening. यानम् इदानीम् आगच्छेत्. The vehicle might come now. मम प्रत्यागमने विलम्बः स्यात्. There could be a delay in my returning. अद्य अध्यापकः पाठद्वयं पाठयेत्. The teacher might teach 2 lessons today. सीता प्रायः पुस्तकं न पठेत्. Sita might not read the book. सा गीतं न गायेत्. She might not sing the song. पिता नूतन वस्त्रं आनयेत्. Father might bring new clothes. धनिकः 10 रूप्यकाणि दद्यात्. The rich person might give 10 rupees. उत्तमं भगिनी। धन्यवादः भगिनी। एवं धातूनां विधिलिङ्गकाररूपाणि वयं एकवचने ज्ञातवन्तः। अधुना बहुवचने कथं भवति इति पश्यामः। यथा पठेत्, पठेतां, पठेयुः इति तत्र युः इति दृश्यते सर्वत्र। बहु पश्यन्ति चेत् प्रथमपुरुषे। एवमेव उत्तमपुरुषे तत्र विसर्गः न भवति। पश्येम, जीवेम, लिखेम इति भवति। वाक्यानि पठामः। इतरेषां धातूनामपि रूपाणि वयं ज्ञास्यामः अग्रिम कक्षासु। रञ्जनी भगिनी। राम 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 भगिनी। राम राम राम। अद्य बान्धवाः मम गृहम् आगच्छेयुः. Relatives might come to my house today. ते फलानि आनयेयुः. They might bring fruits.
छात्राः परश्वः प्रवासं कुर्युः. Students might go on a tour the day after tomorrow. Janaha Nayakam Sammane Eyuhu. People might felicitate the leader. Aham Kavyam Likeyam. I shall write an epic. Vayam Natakam Abhinayam. Abhinaye. Abhinayema. We shall enact the play. Vayam Shvaha Natakam Pashyema. We shall watch the play. सम्यक् भगिनी, धन्यवादः. Thank you. अत्र किमर्थं वाक्यानि आदौ दत्तानि इति चेत् अनुवादः इति कश्चन भागः परिचये अस्ति. तत्र कर्तरि वाक्यं दत्वा एकं परिवर्तनं पृच्छेयुः. विधिलिङ्गलकारे वाक्यं परिवर्तयत, अथवा संस्कृतवाक्यं दत्वा आङ्ग्लभाषायां वाक्यं परिवर्तयत इति पृच्छन्ति, अनुवादं कुरुत इति पृच्छन्ति. तदानीं विधिलिङ्गलकारः अस्ति चेत् किं भवेत्? एकं मैट् अथवा शल् और sometimes could एतानि पदानि उपयोक्तव्यानि भवन्ति. अतः आङ्ग्लवाक्यानि अपि अद्य दर्शितानि. कदाचित् भवतां यदा अनुवादभागं पश्यामः तदानीम् उपयोगाय भवति. अग्रे कथं तस्य एकवचनरूपं बहुवचनरूपम् इत्यादि अग्रिमकक्षायां पश्यामः. So the last class we have learned कर्मणि प्रयोग of वर्तमानकाल. तत्र कश्चन विषयः अवशिष्टः, तदद्य किमिति सम्पूर्णं ज्ञास्यामः. प्रयोगाः त्रिविधाः: कर्तृप्रधानः कर्तरिप्रयोगः, कर्मप्रधानः कर्मणि प्रयोगः, भावप्रधानः भावे प्रयोगः इति ज्ञातवन्तः. तत्र वाक्यानि कर्तरि कर्मणि उभयोः भेदः कः इति ज्ञातं. कर्तरि प्रयोगे in active voice the karta will be in prathama vibhakti, but in passive voice karta will be in tritiya vibhakti, and karma pada will be in dvitiya vibhakti, and kriya pada follows the vibhakti and vachana of karta in kartari prayoga. And in karmani prayoga karma pada will be in prathama vibhakti and kriya pada follows the karma pada. So according to that vachana and vachana will be therefore kriya pada. Idamapi vayam ज्ञातवन्तः. So कर्तरि प्रयोगे कस्य कस्य सम्बन्धः भवति? कर्तृपदस्य क्रियापदस्य च पुरुषवचनसम्बन्धः भवति, परन्तु कर्मपदस्य क्रियापदस्य च पुरुषवचनसम्बन्धः न भवति कर्तरि प्रयोगे. कर्मणि प्रयोगे कर्मपदस्य, किमर्थं? कर्मप्रधानः कर्मणि प्रयोगः. So in karmani prayoga the relation between karma pada and kriya pada vachana sambandha will be there. तत्र वाक्यानि अस्माभिः ज्ञातानि. अत्र यदि कर्मपदं पश्यन्ति, स्तोत्रम् इति पश्यन्ति, तत्र स्तोत्रम् इति एकवचने अस्ति. सो पठ्यते एकवचनं, स्तोत्रे इति द्विवचनं पठ्येते, स्तोत्राणि पठ्यन्ते, ग्रन्थः पठ्यते, ग्रन्थः पठ्यते, ग्रन्थः पठ्यते. एवं अत्र कर्मपदस्य क्रियापदस्य च वचनसम्बन्धः ज्ञायते. तर्हि
पुरुषसम्बन्धः कथम् इति ज्ञातव्यम् अस्माभिः। पुरुषसम्बन्धः इदानीं प्रथमपुरुषे अस्ति वाक्यं बालकेन स्तोत्रं पठ्यते, बालकेन स्तोत्रे पठ्येते, बालकेन स्तोत्राणि पठ्यन्ते इति प्रथमपुरुषवाक्यानि अत्र सन्ति। इदमपि गतपर्याये अस्माभिः ज्ञातं। तत्र रूपाणि कथं भवन्ति? पठ्यते, पठ्येते, पठ्यन्ते, पठ्यसे, पठ्येथे, पठ्यध्वे, पठ्ये, पठ्यावहे, पठ्यामहे इति रूपाणि भवन्ति। यदि अन्यः धातुः अस्ति, if there is other dhatu, can anyone tell that? Jyotsna Bhagini, if it is gam dhatu, गम गम धातोः लट् लकार परस्मैपदरूपाणि कर्मणि प्रयोगः। गम्यते, गम्येते, गम्यन्ते, गम्यसे, गम्येथे, गम्यध्वे, गम्ये, गम्यावहे, गम्यामहे। उत्तमं भगिनी। धन्यवाद। Can you repeat for क्रीड धातु? क्षम्यतां महोदय। क्रीड, क्रीडति। क्रीड्यते, क्रीडेते, सम्यक् वा? हाँ, सम्यक्। क्रीड्यते, क्रीडेते, क्रीड्यन्ते, क्रीड्यसे, क्रीडेथे, क्रीड्यद्वे, क्रीडे, क्रीड्यावहे, क्रीड्यामहे। उत्तमं, धन्यवादः भगिनी। धन्यवादः। एवम् अन्येषां धातूनां रूपाणि कथं भवन्ति इति we have to practice that. This is sample is given here, but we have to practice that. So वन्द् धातोः अपि रूपाणि वयं ज्ञातवन्तः। वन्द्यते, वन्द्येते, वन्द्यन्ते, वन्द्यसे, वन्द्येथे, वन्द्यध्वे, वन्द्ये, वन्द्यावहे, वन्द्यामहे. If it is सेव धातु, then सेव्यते, सेव्येते, सेव्यन्ते, सेव्यसे, सेव्येथे, सेव्यध्वे, सेव्ये, सेव्यावहे, सेव्यामहे इति भवति। तत्र वेङ्कटनरसु महोदय लघु धातोः रूपाणि वदति वा? प्रणाम मान्य। क्षम्यतां, धातु नाम किम्? धातु रूट इति यदुच्यते सः धातु। धातु which dhatu I have to tell? लभ धातु, लभते। लभ्यते, लभ्येते, लभ्यन्ते, लभ्यसे, लभ्येथे, लभ्यद्वे, लभ्ये, लभ्यावहे, लभ्यामहे। उत्तमं महोदय, धन्यवादः। थैंक यू, धन्यवादः मान्य। एवं धातूनाम् अभ्यासः करणीयः। इदानीं पुरुषसम्बन्धः कथं भवति कर्मपदस्य क्रियापदस्य च इति पश्यामः। अत्र एतानि कर्तरिप्रयोगवाक्यानि सन्ति। सः मां कथयति। अत्र इफ् यू ऑब्जर्व हियर all the karmapada are in asmad and yushmat shabda. Saha mam kathayati. Shishuhu avam vandate. Guruhu asman bodhayati. Asman, it is bahuvachana. Mama avam now asman naha. Asman is bahuvachana. Sa tvam tadayati. युष्मत् शब्द त्वं युवां यूयं त्वां त्वा त्वाम इज द्वितीय विभक्ति एकवचन सा त्वां ताडयति परीक्षकः युवां निरीक्षते छात्राः युष्मान् सूचयन्ति. So these are the sentences in कर्तरि प्रयोग.
कर्मणि प्रयोगे कथं भवति? कर्मणि प्रयोगे यथा कर्तृपदं तृतीया विभक्तौ अस्ति, कर्मपदं प्रथमा विभक्तौ, मां मा इति द्वितीया विभक्तौ अस्ति चेत् कर्मपदम् अत्र अस्मत् शब्दस्य प्रथमा विभक्ति एकवचनरूपम् अहम् इति। पुरुषसम्बन्धः कथमस्ति? तत्र पठ्ये इति वयं पठधातोः उत्तमपुरुष एकवचनरूपं ज्ञातवन्तः। In the same way, kathye. Kathye. So the sentence will be saha maam kathayati iti kartari prayogah tena aham kathye. Evameva dvitiya vakyam shishuna avam vandavahe. Tatra avam avam iti dvitrapi samanam iti na avam iti किं प्रथमा विभक्तौ अपि अहम् आवां वयं माम्मा आवाम् इति द्वितीया विभक्तौ अपि समानरूपम् अस्ति, अतः भ्रमः मास्तु। शिशुना आवां वन्द्यावहे, गुरुना वयं बोध्यामहे, तया त्वं ताड्यसे। अत्र पुरुषः किम् अस्ति? मध्यमपुरुषः अस्ति, अतः ताड्यसे इति भवति। परीक्षकेन युवां निरीक्ष्येथे, छात्रैः यूयं सूच्यध्वे इति भवति। अत्र इदानीम् अवलोकयन्ति चेत् वाक्यानि, यदा कर्तरि प्रयोगे अस्मद् and युष्मत् शब्द आर् यूस्ड्, तदा क्रियापदस्य परिवर्तनं न भवति। क्रियापदं सर्वदा कर्तृपदम् अनुसरति, अतः तत्र व्यत्यासः नास्ति। पुरुषानुसारं व्यत्यासः नास्ति। इदानीम् आवाम् इति उत्तमपुरुषे अस्ति। आवाम् इति उत्तमपुरुषे द्विवचने कर्तृपदं भवति चेत् अत्र तथा व्यत्यासः नास्ति। अस्मान् इति स्वीकुर्वन्तु। अस्मान् इति तत्र द्विवचनं द्वितीया विभक्तिः अस्ति चेदपि बोधयति इति प्रथमपुरुषं सूचयति। अतः अत्र यदा कर्मपदम् अस्मत् शब्द और युष्मत् शब्द will be there in kartari prayoga, then kriyapada will not change. But in karmani prayoga, when asmad and yushmat shabdas are karmapada, then if asmad shabda is karmapada, the purusha will be in uttama purusha. If yushmat shabda as karmapada, then purusha will be in madhyama purusha. So there is a change in kriyapada. Kriyapadasya rupam parivartanam bhavati. So the summary, kim kim bhavati iti chet, in kartari prayoga kartrupadam prathama vibhaktyo bhavati, karma padam in karmani prayoga kartrupada will be in tritiya vibhakti. Ekakshanam. So kim bhavati kartrupadam prathama vibhaktau bhavati, karma padam tritiya vibhaktau bhavati. Tritiya vibhaktau bhavati. Evameva karma padam in karmani prayoga, kartari prayoga, kshamyatam. In kartari prayoga, karma pada will be in dvitiya vibhakti, and in karmani prayoga, karma pada will be in prathama vibhakti. So what is next? Kriya pada. The kriya pada follows kartrupada. But in karmani prayoga, kriya pada follows karma pada. So in kartari prayoga, kriya pada can be parasmaipadi or atmanepadi. So example, saha pustakam patati, saha devam vandate. Both can be there. But in karmani prayoga, kriya pada should be in atmanepadi only. So saha pathyate
इति आत्मनेपदरूपमेव वन्द्यते कर्मणि प्रयोग कर्मणि रूपं पठ्यते इति वन्द्यते इति आत्मनेपदरूपम् आत्मनेपदरूप ऑफ रूप इन कर्मणि अग्रिमः कः अंशः इति चेत् कर्तृक्रियापदयोः पुरुषवचनसम्बन्धः कर्तरि प्रयोगे भवति बट इन कर्मणि प्रयोग कर्मपद बट इन कर्मणि प्रयोग कर्तृपद क्रियापदयोः पुरुषवचनसम्बन्धः न भवति. So in कर्तरि प्रयोग if the कर्मपदास वचन will be changed एकवचनं द्विवचनम् इति व्यत्यासः भवति चेत् क्रियापदस्य रूपं न परिवर्तते. For example, we have seen बालकः स्तोत्रं पठति. बालकः स्तोत्रे पठति. बालकाः स्तोत्राणि पठन्ति. So there is a change in karmapada, prathama vibhakti, dvitiya vibhakti and tritiya vibhakti. But the kriyapada remains as it is, pathati, pathati, pathati. But in karmani prayoga, if the vachana of karmapada is changed, then kriyapadas vachana is also changed. Example, बालकेन स्तोत्रं पठ्यते. बालकेन स्तोत्रे पठ्येते. बालकेन स्तोत्राणि पठ्यन्ते. Like that. And in Kartari Prayoga, when Asmad and Yushmat Shabdas are used as Karmapada, then there is no change in Kriyapada. There is no change in the form of Kriyapada form is not changed. Example, we have seen Saha Mam Kathayati. Mam Kathayati. Mam iti Asmat Shabda is used there, but Kathayati is, there is no change in according to if Asmat Shabda is used, then it should be changed in Uttama Purusha, but there is no change in Uttama Purusha. Evameva Karmani Prayoge. If Asmat Shabda is used as Karmapada, then Kriyapada will be in Uttama Purusha. If Yushmat Shabda is used as Karmapada, then Kriyapada will be in Madhyama Purusha. So there is a change in Kriyapada Rupa. This we have to remember. So etavantaha amshaha कर्तरि कर्मणि प्रयोगयोः भेदं ज्ञातवन्तः. तत्र अभ्यासं किञ्चित् कुर्मः. अन्यथा कथं वाक्यरचना कथं करणीया इत्यादि न ज्ञायते. सरोजा सागर भगिनी. So the 1 minute. The धातवः अत्र निर्दिष्टाः. तदनुगुणं वाक्यरचना करणीया. अस्तु भगिनी. छात्रेण लिख्यते. बालिकया पीयते. अध्यापकेन दृश्यते. गायिकया गीयते. मात्रा पच्यते. तैः श्रूयते. सैनिकैः सेव्यते. लताभिः वर्ध्यते वा? वृद्ध इति धातुः. वृद्ध्यते. सम्यक्. अस्माभिः
क्षाल्यते भवद्भिः स्मर्यते उत्तमं भगिनी। एवं धातुं दृष्ट्वा वयं तस्य कर्मणि प्रयोगे कथं वाक्यं भवति इति ज्ञातवन्तः। So now we will change the same sentences into kartari. Let us practice that. So Srilata Bhagini. So you have to change all the sentences into kartari prayoga. Oh. बालकः पठति सम्यक्। छात्रः लिखति बालिका पिबति अध्यापकः पश्यति गायिका दृश्यति also can I tell ना like no दृश्यते no दृश्यति इति कर्तरी रूपं न खलु पश्यति दृश्य धातु कर्तरी form will be पश्यति अध्यापकः पश्यति गायिका गायति माता पचति सः शृणोति सः शृणोति तैः इति अस्ति वाक्ये ओके सः ते शृण्वन्ति ते शृण्वन्ति सैनिकैः सैनिकाः सेव्यन्ते सेव्यन्ते वा सेव इस् आत्मनेपदरूपम् isn't it? आत्मनेपदमेव वन्दते वन्देते वन्दन्ते सेवते सेवते सेवेते सेवन्ते सेवन्ते सम्यक् सैनिकाः सेवन्ते लताः वृद्ध्यन्ते वर्धते इति एकवचनं वर्धन्ते sorry लताः वर्धन्ते अस्माभिः क्षाल्यते अहम् आवां वयं क्षाल्यामहे sorry वयं क्षाल्यामहे भवद्भिः स्मर्यते क्षालयामः क्षाल्यते भवन्तः स्मृतात् स्मरति इति एकवचनं ओके स्मरति स्मरतः स्मरन्ति सो भवन्तः स्मरन्तः भवन्तः स्मरति स्मरतः स्मरन्तः स्मरन्ति स्मरन्ति ओके भवतः स्मरन्ति सम्यक् भवन्तः स्मरन्ति धन्यवादः भगिनी एवं प्रयोगपरिवर्तनम् इति उच्यते सो सेकेंड एक्सरसाइज अत्र इदानीं वयं किं ज्ञातवन्तः कर्मणि प्रयोगे क्रियापदं कर्तृपदम् अनुसरति इति ज्ञातवन्तः अत्र वाक्यानि दोषयुक्तानि दत्तानि फॉर एग्जांपल देयर आर incorrect sentences are there you need to correct the sentences example if in kartari prayoga the sentence will be balakaah kridanti balakaihi kridyante is wrong because there is no karma pada here so we cannot change the kriya pada into bahuvachana so balakaihi kridyate will be the answer in the same way we have to
do the exercises now. So कः वदति? अत्र सम्यक् अवधानं दत्वा वक्तव्यं, because there are द्विवचना बहुवचना sentences also there. जयंती भगिनी. नमस्ते भगिनी. नमस्ते. शूरौ युध्येते शूराभ्यां युध्येते शुद्धं शूराभ्यां उद्यन्ते. You need to first change the shurabhyam. It is in dvivachana, dvitiya vibhakti, right? Shu. So you have to dvitiya vibhakti. You have to change it to tritiya vibhakti. Yes. शूरेण शूराभ्याम् इत्येव तृतीया अस्ति. शूराभ्यां युध्येते इति सम्यक् वा? किं भवति? I didn't understand. So if you observe the first sentence, so one thing here, the yudhyete will remain same as it is, because it is yudha dhatu is atmanepada, so it will be same in karmani also. So here, if you observe here, balakaihi is dvivachana, so they have given the kriyapada in balakaihi is bahuvachana, kshamyatam, balakaihi is in bahuvachana, so kriyapada also they have given in bahuvachana. But karmani prayoga, it is wrong. Why? It is wrong. Because kriyapada follows the karmapada, right? So we have to correct the sentence balakaihi kridyate. So in yudha dhatu it will remains as it is. So you can try next sentence. Tabihi giyante. Tabihi giyante. Taha gayanti. Tabihi Tabihi gayate. So gayati, it is kartari form. So what will be the karmani? Gayati giyate. Giyate. So patati patyate gayati giyate. So what is the correct form now? Tabihi giyate. Samyak. Te patanti taihi te patanti. You need to change in the second sentence the kriya pada taihi padyate. Patyate. Samyak. Patyate. Vayam vandamahe asmabihi vandatu vandate vandete vandyante asmabihi asmabihi vandate. What is the karmani form? Vandate vandyate samyak. Vandyate. Asmabihi vandyate. Mataraha patayanti matrubihi patyate. Samyak. Adhuna avagatam khalu bhagini? धन्यवादः. सम्यक्. एवं कः दोषः इति अस्माभिः ज्ञातम्. यदि बहुवचने अस्ति, कर्मणि प्रयोगे कर्तृपदं भिन्नवचने अस्ति, परन्तु क्रियापदं कर्तृपदं न अनुसरति. It doesn't follow the कर्तृपद. So अत्र सर्वत्र किं
प्रथमपुरुष तत्तद् विभक्तिः एकवचनम् एव भवति। शूराभ्यां युध्येते ताभिः गीयते, शूराभ्यां युध्यते इति भवेत्। ताभिः गीयते, तैः पठ्यते, अस्माभिः वन्द्यते, मातृभिः पाठ्यते इति रूपाणि भवन्ति। जयलक्ष्मी भगिनी, can you hear me? जयलक्ष्मी बद्रीनाथ। हाँ महोदय, Yes. नमस्ते। नमस्ते। बालकः क्रीडन्ति, बालकैः क्रीड्यन्ते, बालकैः क्रीड्यते। दुर्जनाः निन्दन्ति, दुर्जनैः निन्द्यते। सम्यक्। आवां पश्यावः, आवाभ्यां दृश्यते। युवां गच्छतः, युवाभ्यां गम्यते। वयं वर्धामहे, अस्माभिः रुद्यते। सेवकौ शृणुतः, सेवकाभ्यां श्रूयते। सम्यक् भगिनि। अन्येपि ज्ञातवन्तः इति चिन्तयामि। अग्रे कर्तरी वाक्यं भवति। You need to change the sentence into कर्मणि प्रयोग। अत्र क्रमशः परिवर्तनं कुर्वन्तु। फॉर एग्जांपल, छात्रः श्लोकं पठति। Just remember the rules of कर्मणि प्रयोग. First कर्तृपदा will be in तृतीया विभक्ति। छात्रः छात्रेण, श्लोकम् इति अस्ति। We need to know the linga of the karmapada. Shlokam, it is in Dvitiya vibhakti, but it is pullinga. So shlokaha is prathama vibhakti. Pathati karmani pathyate. Astu. Kaha vadati idanim vakyam? Ram Babu iti Vishnupriya Bhagini. नमस्ते भगिनी। नमस्ते। छात्रेण श्लोकं पठ्यते। श्लोकः पठ्यते। गणेशः युक्तं गणेशेन मोदकः खाद्यते। मोदकम is नपुंसकलिंग। मोदकं खादते। खादति खाद्यते। सम्यक्। निर्वाहकेन यात्रापत्रं नपुंसकलिंग। दद्यते ददाति दीयते। दीयते। अर्चकेन पुष्पं अर्प्यते। पुष्पाणि you can pushpani is in vanam vane vanani in the same way. Pushpani okay. Pushpani अर्प्यते। Pushpani is in bahuvachana, so अर्प्यन्ते सम्यक्। सः तृतीया विभक्ति तेन देवान् नमति। तेन देवाः नम्यते एकवचन। बहुवचन सः एकवचन। देवान् नम्यन्ते। सम्यक्। महिलायाः महिलया सम्यक्। शाटिका प्लूरल् बहुवचनं।
शाटिकाः क्षाल्यन्ते सम्यक् अहं फलं खादामि अहं तृतीया विभक्ति न जानामि अहम् आवां वयं मां मा आवां नौ अस्मान्नः मया मया फलं खाद्ये no. मया फलं खाद्यते ओके अधुना उत्तराणि पश्यन्तु उत्तमः प्रयत्नः भगिनी धन्यवादः अत्र श्लोकः इति पुल्लिङ्गः यात्रापत्रं टिकेट् निर्वाहकः इस् कंडक्टर अत्र अवलोकयन्तु पुष्पाणि पुष्पम् इति नपुंसकलिङ्गः पुष्पं पुष्पे पुष्पाणि इति बहुवचनरूपम् अतः अर्प्यन्ते इति बहुवचनम् अत्रापि देवाः शाटिकाः इत्यादि बहुवचने अस्ति अतः क्षाल्यन्ते नम्यन्ते इति बहुवचने अस्ति इदानीम् अत्र कर्मणि प्रयोगे वाक्यानि सन्ति तस्य कर्तरि प्रयोगे वाक्यपरिवर्तनं करणीयम् पुनः इदानीं नियमः कः इति स्मर्तव्यः कः इति स्मर्तव्यं कर्तरि प्रयोगे कर्ता विल बी इन प्रथमा विभक्ति and कर्मपद will be in द्वितीया विभक्ति क्रियापद it follows कर्तृपदास पुरुष and वचन so for example छात्रैः कोलाहलः क्रियते छात्रैः it is in बहुवचना so प्रथमा विभक्ति will be छात्राः कोलाहलः it is पुल्लिंगा so the द्वितीया विभक्ति पुल्लिंगा and एकवचना द्वितीया विभक्ति will be कोलाहलं क्रियते so छात्राः is बहुवचना that's why कुर्वन्ति क्रियते करोति is एकवचना करोति कुरुतः कुर्वन्ति छात्राः कोलाहलं कुर्वन्ति अग्रे कः वदति राम बाबू इति महोदय प्रयत्नं करोतु आं भगिनि छात्रैः कोलाहलः क्रियते छात्राः कोलाहलं क्रियन्ते कोलाहलं कुर्वन्ति मया गृहपाठं लिख्यन्ते अहं गृहपाठः लिखामि गृहपाठाः इति it is in plural गृहपाठ but in कर्तरि प्रयोगं we go by aham right aham गृहपाठाः लिखामि पाठः is pullinga so ramam ramau raman what will be the grihapatah what is the द्वितीया विभक्ति बहुवचन of गृहपाठः गृहपाठान् सम्यक् गृहपाठान् लिखामि उत्तमम् भवतः लेखन्यः नीयन्ते भवान् लेखन्यः नीयति लेखनी it is like nadi shabda लेखन्यः लेखनी नीयते लेखन्यः is in बहुवचना so लेखनी नदीः will be नद्या नदीः is द्वितीया बहुवचना so what about लेखनी लेखन्यः लेखनीः okay Bagini, I will practice and come back. Okay, Mahadev. No problem. Just I will read these sentences. Chhatraah kolahalam kurvanti. Astu. Ahameva सूचयामि कथमिति
अत्र इदानीं लेखनी इति ईकारान्त स्त्रीलिङ्गः। लेखनी, लेखन्यौ, लेखन्यः, लेखनीं, लेखन्यौ, लेखनीः इति भवति। भवान् लेखनीः नयति। दरिद्रेण प्रथमा किं भवति? दरिद्रः। कष्टं नपुंसकलिङ्गः, कष्टम् इत्येव। सह्यते इति अस्ति, अतः सहते। दरिद्रः कष्टं सहते। तेन मित्रं भर्त्स्यते। तेन इति तच्छब्दः तृतीया विभक्ति। सः मित्रं भर्त्सयति। अग्रे शिक्षकेन कार्यक्रमाः ईक्षन्ते। ईक्षन्ते इत्युक्ते पश्यति इति अर्थः। तत्र ईक्ष धातुः भवति। शिक्षकः कार्यक्रमाः इति अस्ति। कार्यक्रमाः प्रथमा बहुवचनम्, अतः कार्यक्रमान् इति द्वितीया बहुवचनं। शिक्षकः इति एकवचने अस्ति, अतः ईक्षते इति। जनकः जनकेन पुत्रः श्लाघ्यते। श्लाघ्यते किं? प्रेजिंग इति अर्थः। जनकः पुत्रं, पुत्रः इति प्रथमा एकवचनम्। अत्र कर्तरिप्रयोगे द्वितीया विभक्ति एकवचनरूपं पुत्रं। श्लाघ्यते, श्लाघयति। नेक्स्ट सेंटेंस। भगिन्या अनुजः क्षम्यते। भगिन्या, भगिनी इति ईकारान्त स्त्रीलिंग शब्दः। भगिन्या इति तृतीया विभक्तिः। सो भगिनी इज प्रथमा विभक्ति। भगिनी, भगिन्या अनुजः क्षम्यते। भगिनी अनुजम्, अनुजम् इज द्वितीया विभक्ति। क्षम्यते, क्षाम्यति इति एवं वाक्यानि कर्मणि प्रयोगतः कर्तरि प्रयोगे भवन्ति। एतेषाम् इतोपि अभ्यासः करणीयः। तर्हि अद्य किं किं ज्ञातम् अस्माभिः? जलमुच् शब्दः। भिषज्, जलमुच् इत्युक्ते क्लौड् इति अर्थः। भिषज् वैद्यः, डॉक्टर। स्रज्, स्रज् इत्युक्ते माला इति अर्थः। गार्लैंड। स्रज् इत्युक्ते माला। एवं विधिलिङ्गलकारस्य परिचयः प्राप्तः। पुनः वाक्यरचनां ज्ञातवन्तः। तत्र इतोपि अभ्यासः अपेक्षितः अस्ति। अग्रिमवर्गे कुर्मः। कर्मणि प्रयोगस्य नियमान् ज्ञातवन्तः। एवमेव कर्तरि तः कर्मणि प्रयोगे वाक्यपरिवर्तनम् एंड फ्रॉम कर्मणि टू कर्तरि वाक्यपरिवर्तनं ज्ञातवन्तः। प्रश्नाः सन्ति चेत् अधुना पश्यामः। पठ धातोः परस्मैपदरूपं किं भवति? पठति इति भवति। कर्मणि प्रयोगे पठ्यते इति भवति। आम्, कर्मणि प्रयोगे आत्मनेपदप्रत्ययानां प्रयोगः तत्र भवति, अतः पठ्यते इति पठ धातोः कर्मणि रूपम्। निरीक्ष्यते मीनिंग सुपरवाइजिंग इति यदुच्यते, परीक्षा नियन्त्रकः। सो सुपरविजन इत्यर्थः स्वीकर्तुं शक्यते। What is the meaning of shala? So it is in maybe in sangrahya vishayaha. In that portion, the word is there. Shala means brother-in-law or wife's brother. We can say that. So karmani to kartari we have practiced. Archaka. Archaka pushpaihi is not correct because if you observe the vana shabda, vanam vane vanani, vanam vane vanani, the dvitiya form will be as prathama vibhakti. So pushpaihi ekakshana kutra asti tat archakah pushpani arpayati. अत्र द्विवचनम् एव अस्ति खलु। पुष्पाणि इति द्विवचनम् अस्ति। इदं कर्तरितः कर्मणि अस्ति। तृतीया विभक्ति वेर वी ओनली द what
Karta will be in Tritiya Vibhakti, not karma, karma pada. So that's why Archakena is Tritiya Vibhakti. Pushpaihi iti doshaha. Pushpani is Prathama Vibhakti. Pushpaihi is Tritiya Vibhakti. That's why Archakena Pushpani Arpyante. Pushpaihi iti doshaha. Kshamyati iti kshamyate. Kshamyati iti forgiving. If somebody does anything wrong, forgiving them. Kshamyati. Kshamam karoti iti arthaha. Kshamyati is kartari. Kshamayati is nijanta. Dhatus are same. So all the questions are answered. Evam agre abhyasam kurmah anyesham. Parantu kim prayaha in the upcoming maybe after one session you will have test based on Vishesha Visheshana and Sandhi and Karmani Prayoga. Test will be maybe during Deepavali, test will be there. Regarding that, other information will be given in the next class. Ataha pathantaha bhavantu. Dhanyavadaha. Ram Ram Ram.